आर्यचाणक्यसिद्धकालस्ति जनेषु कमलावितरन्तु महराजितने कमला मम गृहे नयामि प्रभाते निकरिष्यामि तथा करोतु भवान्। चन्द्रगुप्तस्य मन्त्री चाणक्य एतत् तस्य गृहम्। अत्र तैलिक समीपे पीठं पुस्तकानि धनपुत्र अत्र तु नास्ति द्वितीयप्रकोष्ठं प्रविश। आश्चर्यं शैत्यम् अधिकम् अस्ति गगनसर्पे एवं सन्ति तथापि एषः महान्। स्वयं कमलस्य उपयोगं न करोति पुण्यस्य अध्यासः न करोति आश्चर्यम्। तर्हि चाणक्यं पृच्छामि ज्ञानतत्त्वस्य रहस्यम्। एतत् अस्माकं साहसम् आर्य वयं चोरा स्मः चोराकार्येण आगतः महोदय आश्चर्य अस्ति। शैत्यम् अस्ति कमलस्य समीपे सन्ति तथापि भवान् किमर्थम् उपयोगं न करोति एते कमला मम कृते न दरिद्रजनानां कृते सन्ति यत् वस्तु अस्माकं